ओं श्री महालक्ष्मी च विद्महे विष्णु पत्न्यै च धीमहि தன்னோ லக்ஷ்மி பிரச்சோதயாத். ஸ்ரீ குருபியோ நமஹ. அனைவருக்கும் நமஸ்காரம். இன்று வெள்ளிக்கிழமை நாம் ஸ்ரீ வேதாந்த தேசிகர் இயற்றிய ஸ்ரீ ஸ்துதி பாராயணம் செய்யலாம். வேதாந்த தேசிகர் ஒரு பக்தனுக்காக காஞ்சிபுரம் வரதராஜ பெருமாள் கோவிலில் பெருந்தேவி தாயார் சன்னதியில் மனமுருகி ஸ்ரீ ஸ்துதியை பாடினார். அதாவது ஸ்ரீயான மகாலட்சுமியை போற்றி பாட இதை கேட்டு மனமுருகிய மகாலட்சுமி தேவி தங்கத்தை கனகதாரை போல் மழையாக பொழிந்தாள். இந்த ஸ்ரீ ஸ்துதி இப்போதும் திருமலையில் ஒலிக்கிறது. இந்த ஸ்ரீ ஸ்துதியின் மகிமையாலேயே திருமலை திருப்பதி உண்டியலில் காணிக்கை கோடிக்கணக்கில் குவிந்து கொண்டிருப்பதாக சொல்லப்படுகிறது. அதனால் மகாலட்சுமி மற்றும் பெருமாளின் மனதை உருகச் செய்யவும் வற்றாத செல்வ வளம் பெருகவும் ஸ்ரீ ஸ்துதியை தினமுமே பாராயணம் செய்வது உத்தமம். அல்லது செவ்வாய் வெள்ளி பண்டிகை தினங்களில் பாராயணம் செய்வதை வழக்கமாக்கிக் கொள்ளலாம். இதை இந்த நன்னாளில் பாராயணம் செய்வதால் தரித்திரம் விலகி சகல சம்பத்துகளும் ஆயுள் ஆரோக்கியம் மற்றும் ஸ்ரீ மகாலட்சுமி கட்டாட்சம் முதலியவைகளும் பெற்றிடலாம். ஸ்தோத்திரத்தை பார்க்கலாம். வேதாந்த தேசிகர் இயற்றி ஸ்ரீ ஸ்துதி. ஸ்ரீ ஸ்துதிஹி ஸ்ரீ கனகதாரா லக்ஷ்மி ஸ்தவ ராஜக. ஸ்ரீமதே ராமானுஜாய நமக. श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। माणातीतप्रतितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमा प्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलदावद्वरे वापि यस्याः स्थानं यस्या सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरणवधिगुणा सूयसे सा कथं त्वं स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना तामेव त्वाम् अनितरगतिस्तोतुमाशं समानः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयम्। सेवापेक्षा तव चरणयो श्रेयसे कस्य न स्यात् यत्सङ्कल्पाद् भवति कमले यत्र देहिन्यमीषां जन्मस्तेम प्रलयरचना जङ्गमा जङ्गमानां तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम् निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं शेषचित्तं विमलमनसा मौलयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्या विशेषाः उद्देश्यत्वं जननि भजतो रुञ्जितोपाधिगन्धम् प्रत्यग्रूपे हविषि युवयोर् एकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणः नावच्छेदं भजति महिमा नर्तयन्मानसं नः पश्यन्तीषु श्रुतिषु परितः सूरिबृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या ददति युवयोरक्षशारप्रचारम् अस्येषाणा त्वमसि जगतः संश्रयन्ती मुकुन्दम् लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान् एवमावर्तयन्तः नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचक्युस्त्वां प्रियसहचरीम् एकमत्योपपन्नाम्। प्रादुर्भावैरपि समतनुः प्राद्वमन्वीयसे त्वम्। दूरोक्षिप्तैरिव मधुरता दुग्धराशिस्तरङ्गैः दत्ते शोभां हरिमरकते तावकी मूर्तिराद्या तन्वी तुङ्गस्तनभरणता तप्तजाम्बूणदाभा यस्यां गच्छन्त्युदयविलयैर्नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुदन्वा यस्यां नित्यं नयनशतकैर्येकलक्ष्यो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेक्षैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्बोराशेरधिकतसुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्तगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भः कनकक्लेशैरभ्यपिञ्चन् गजेन्द्राः आलोक्य त्वाम् अमृतसहजे विष्णुवक्षस्थलस्तां शापाक्रान्ता शरणमगमन् सावरोधाः सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति आर्तत्राणव्रतिभिरमृता सारणीलाम्बुवाहैः अम्बोजानाम् उषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्यामहमहमिकां तन्वते सम्पदोगाः योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनायां तेषां भूमे धनपतिगृहात् अम्बरादम्बुदेर्वा दारा निर्यान्त्यधिकमधिकं वाञ्छितानां वसूनां श्रेयस्कामा कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदितास्रग्विनः सञ्चरन्ति ऊरीकर्तुं कुशलमखिलं जेतुमादीनरातीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्यामविद्याम् अम्बस्तम्भावधिकजननग्रामसीमान्तरेकाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीडं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गः प्रशमनफलं वैदिकं धर्मसेतुं सेवे देवि त्रिदशमहिला मौलिमालार्चितन्ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलहरी लब्धसब्रह्मचर्यैः धर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितमणदैरार्दयेता कटाक्षैः सम्पद्यन्ते भवभयतमी बाणवस्त्वत्प्रसादात् भावा सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वामहमिह यतः शीतलोदारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान् माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूयः प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसा मौलिमन्दारमाला। सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे। सैषा देवी सकलभुवनप्रार्थना कामधेनुः कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा। नित्यामोदा निगमवचसा मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे। सैषा देवी सकलभुवनप्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यैः कल्पमानं प्रजानां। सरसिजनिलयाय स्तोत्रं एतः पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति। उपचितगुरुभक्तेरुत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां। सरसिजनिलयाय स्तोत्रं एतत् पठन्तः सकलकुशलसीमा सार्वभौमा भवन्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। इति श्रीवेदान्तदेशिकविरचिता श्रीस्तुति सम्पूर्णा। श्रीगुरुभ्यो नमः। हरिः ओम्।